ऋचा सत्यप्रिये द्वे प्रवाचिके तावत् प्रस्तोष्यतः एताम् अभिनवां वार्तावलीम्। आत्मार्थं जीवलोकेऽस्मिन् को न जीवति मानवः, परं परोपकारार्थं यो जीवति स जीवति। सकल सुहृद जनान् नमस्कृत्य प्रस्तूयते एषा सर्वजनप्रिया वार्तावली। अहमस्मि ऋचा, एषा च अस्ति सत्यं प्रियत्वं च आदधति मदीया सहभागिनी सत्यप्रिया। अयि कर्तव्यपरायणे ऋचे, किमस्ति अस्मदीयं सद्यस्तनं प्रस्तूयमानम् अङ्कवैशिष्ट्यम्? सद्यस्तने अंके अमृता चिकित्सालयस्य लोकार्पणपरः वृत्तान्तः, संस्कृतविज्ञानयोः परस्परमैक्यभावं ख्यापयन् साक्षात्कारः, अथ अन्ते गीतप्रस्तुतिः च सक्रमं वैशिष्ट्यम् आदधति। अहो महान् प्रमोदः। अत्र स्वास्थ्य क्षेत्रे चिकित्सालयोद्घाटनपरा उपलब्धिगीतिः अपि प्रस्तोष्यते। एतस्मिन् क्षेत्रे तु भारतं सूच्यौषधादि मैत्रीव्याजेन अपि उत्तमं मैत्रीभावं ख्यापयत् एव अस्ति। मैत्रीभावम् एव तावत् ख्यापयति अस्मदीयं सुभाषितमपि। आपन्नाशाय विबुधे कर्तव्या सुहृदो मलाः, न तरत्यापदं कश्चित् योऽत्र मित्र विवर्जितः। बुद्धिमान को संकट काल के लिए उत्तम मित्र बनाना चाहिए, क्योंकि इस संसार में कोई मित्र बिना संकट से पार नहीं हो सकता। Wisdom should need to make best friends for crisis, as only they can escape from adverse conditions. सत्यं सकलविध संसारः तु मैत्री भावनया एव जेतुं शक्यः। सखि, सम्प्रति तु संसरन्त्यः दैशिक्यः वैदेशिक्यः च वार्ताः सन्ति प्रस्तोतव्याः। प्रधानमन्त्रिणा नरेन्द्र मोदिना ऐषमः स्मार्ट इंडिया हैकाथॉन इत्येतस्य समापन समारोहः सम्बोधितः। अत्र अवसरे प्रधानमन्त्रिणा युवनवाचारकाः जय अनुसन्धान इत्युद्घोषस्य ध्वजवाहकत्वेन वर्णिताः। अनुसन्धान नवाचारयोः जीवने अत्यावश्यकता तेन प्रतिपादिता। प्रधानमन्त्री नरेन्द्र मोदी मोहाली नगरे होमी भाभा कर्करोग चिकित्सालयानुसन्धान केन्द्रस्य लोकार्पणं कृतवान्। प्रोक्तवान् यत् देशे 6 स्तरेषु कार्यानन्तरं स्वास्थ्य सुविधासु स्थितिः समीचीना दृश्यते, अथ विगतेषु 8 वर्षेषु सकारात्मकरीत्या कार्याणि सम्पन्नानि इति। न्यायमूर्तिः उदयोमेश ललितः भारतस्य अभिन्व मुख्य न्यायाधीशः जातः। राष्ट्रपतिः द्रौपदी मुर्मुः राष्ट्रपतिभवने आयोजिते समारोहे मुख्यं न्यायाधीशं ललितं पदगोपनीयतायाः शपथम् अग्राहयत्। स्वदेशे विनिर्मित विमानवाहकपोतः विक्रान्तः सितम्बर मासस्य 2 दिनाङ्के नौसेनायां सम्मिलितः करिष्यते। विमानवाहकपोते 2200तः अपि अधिकाः प्रकोष्ठाः सन्ति, येषु महिलाधिकारिणां कृते, महिलाग्निवीराणां च कृते विशेषकोष्ठाः सम्मिलिताः सन्ति। वाराणस्याः ज्ञानवापी प्रकरणे शृंगारगौरी दर्शनार्चनाम् अवलम्ब्य पञ्जीकृतायां याचिकायां वादिप्रतिवादीति पक्षद्वयेन जनपदीय न्यायालये मन्तव्यं प्रस्तुतम्। पक्षद्वयस्य मन्तव्यश्रवणानन्तरं जनपद न्यायालयेन निर्णयः सुरक्षितः। न्यायालयेन कथितं ज्ञानवापी प्रकरणे निर्णयः सितम्बर मासस्य 12 तिथौ श्रावयिष्यते। विदेशमन्त्री डॉक्टर एस जयशंकरः ब्राजील देशस्य स्वीय समकक्षेण कार्लोस फ्रांका इत्येतेन समं भारत ब्राजील संयुक्तायोगस्य 8मे सम्मेलने सहाध्यक्षतां कृतवान्। देशद्वयेन प्रसारण कराधान क्षेत्र सम्बद्धानि सन्धिपत्राणि अपि हस्ताक्षरितानि। उज्बेकिस्तानस्य ताशकंद नगरे आयोजिते संघाई सहयोग संघटनस्य रक्षामन्त्रिणां सम्मेलने रक्षामन्त्रिणा राजनाथ सिंहेन आतंकवादं विरुध्य सदस्यदेशान् सम्मिलित प्रयासार्थं समाहूतवान्। तेन यूक्रेन स्थितिम् आलक्ष्य भारतपक्षतः चिन्ता प्रकटिता। संवादमाध्यमेन प्रकरणस्य समाधानाय परामृष्टं तेन। प्रवाहि वार्तासु अमृता चिकित्सालयस्य वार्तावृत्तान्तं स्वास्थ्य क्षेत्रे भारतस्य दृढसंकल्पं द्योतयति। आम्, एशियायाः बृहत्तमः चिकित्सालयः एषः ननु संवित्तः। भवन्तु परोपकाराय सतां विभूतयः। अचिरमेव प्रधानमन्त्री नरेन्द्र मोदी अमृतानन्दमयी मठद्वारा विनिर्मितम् अमृता चिकित्सालयं लोकाय समार्पयत्।
शासकीयेतर सहयोगेन विनिर्मितम् एतं चिकित्सालयम् आश्रित्य प्रस्तूयते तावत् वृत्तम्। आध्यात्मिकता भवति यदि ये मूले सेवा च भावभूमिः यदि या। एतादृशमेव अमृताख्य चिकित्सालयं राष्ट्रीय राजधानी क्षेत्रस्थान् समेत्य उत्तरभारतीयाः आशापुञ्जरूपेण परिपश्यन्तः सन्ति। यतः चिकित्सालय विशेषः एषः अस्मदीय परम्परायां जनकल्याणतः जगत्कल्याण सिद्धान्तमपि उज्जीवयति। हरियाणा राज्यस्य फरीदाबाद नगरे एशिया महाद्वीपस्थस्य बृहत्तम निजी क्षेत्रीयस्य अमृता चिकित्सालयस्य उद्घाटनावसरे प्रधानमन्त्री नरेन्द्र मोदी दीपं प्रज्वाल्य कार्यक्रमारम्भं कृतवान्। माता अमृतानन्दमयी मठ इत्येतद्द्वारा नवनिर्मितस्य अमृता चिकित्सालयस्य उद्घाटनक्रमे प्रधानमन्त्रिणा देशस्य पारम्परिक चिकित्सकीय ज्ञानस्य वैशिष्ट्यं प्रतिपादितम्। तेन उक्तम् आयुर्विज्ञानं स्वयम् उपवेदस्वरूपमेव इति। प्रधानमन्त्री प्रावोचत् भारतम् एतादृशं हि राष्ट्रं यत्र चिकित्सा सेवा स्वरूपा अथ आरोग्यं च दानस्वरूपमेव इति। एतया एव रीत्या अध्यात्मं चिकित्सा च परस्परं संयुते भवतः। मठविनिर्मितः चिकित्सालयः नूनं सेवाभावस्य अमृतफलमेव इति प्रधानमन्त्री स्वीये संबोधने निरूपितवान्। हमारे धार्मिक और सामाजिक संस्थानों द्वारा शिक्षा, चिकित्सा से जुड़ी जिम्मेदारियों के निर्वहन की ये व्यवस्था एक तरह से पुराने समय का पीपीपी मॉडल ही है। इसे पब्लिक प्राइवेट पार्टनरशिप तो कहते ही है, लेकिन मैं इसे परस्पर प्रयास के तौर पर भी देखता। अमृता चिकित्सालय विशेषः चिकित्सायाः परम् आरोग्यार्थं जनकल्याणकरः चैतन्य संवर्धकः सिद्ध्येत् इति प्रधानमन्त्रिणा आशा प्रकटिता। एतेन सह एव कोरोना संक्रमणमये संघर्षशीले समये अपि सामाजिक धार्मिक संस्थानां समुचिता भूमिका अपि तेन सविशेषं स्पष्टीकृता। महामारीतः आत्मानं रक्षितुं सूच्यौषध प्रयोगाय सर्वे सम्भूय एव जनजागरूकता प्रसारणे सर्वविध साहाय्येन अन्विताः इत्यपि तेन संस्मृतम्। एतस्मिन् अमृतकालखण्ड विशेषे सामूहिक प्रयासैः परिवर्तनानि अपि आयान्ति इत्यपि अनुभवितुं शक्यमेव इति तेन उक्तम्। 60 शय्या समन्विते अमृता चिकित्सालये पृथग्भूते प्रभागे 300 शय्याः तु बालकेभ्यः सन्नियोजिताः सन्ति। अत्र च 81 अन्योन्यचिकित्सा विभागाः, 64 शल्यचिकित्सा प्रकोष्ठाः, गभीरपर्यवेक्षार्थं च 33,500 संख्याकाः शय्याः जनसौविध्यार्थम् अवाप्ताः भवेयुः। गिरीशमिश्रकृतं नारायणदत्तानोदितं वार्तावलीवृत्तं डीडी न्यूज़। ऋचे एतादृशं सौविध्ययुतं चिकित्सालयं विज्ञाय प्रतीयते यत् भारतं स्वीयां परोपकारपरां वैज्ञानिकीं च परम्परां यथावस्थमम् एव निर्वहति इति। आम, भारतस्य प्रतिष्ठे द्वे संस्कृतं संस्कृतिस्तथा सेवापरायणा संस्कृतिः प्रस्तुता अधुना संस्कृतं प्रस्तूयते। अद्य अस्मदीय त्रिज्या प्रभागान्तर्गत संवादाय विशिष्टातिथिरूपेण विराजते खड्गपुरस्थे भारतीय प्रौद्योगिकी संस्थाने कार्यरता
वैदिक विज्ञान निष्णाता संस्कृतानुरागिणी डॉक्टर अनुराधा चौधरी। तर्हि दर्शकाः गच्छामः तावत् संस्कृत विज्ञानयोः महत्तां ख्यापयन्तं साक्षात्कारं प्रति। डॉक्टर अनुराधा चौधरी नाम वैदिक विदुषी, या हि खलु भारतीय मनोविज्ञानम् अवलम्ब्य अध्ययनाध्यापनानुसन्धान क्षेत्रस्य उत्कर्षाय न हि केवलं भारते प्रत्युत अधिविश्वं कार्यरता अस्ति। डॉक्टर चौधरी वर्या वैदिक मन्त्रेषु निहितां परिवर्तनकारी शक्तिम् अवलम्ब्य सम्पूर्णे विश्वे अस्माकं संस्कृतपरां वैज्ञानिकतां संस्कृतिं च प्रसारयति। वर्तमान समये खड़गपुरस्य भारतीय प्रौद्योगिकी संस्थानस्य मानविकी सामाजिक विज्ञान विभागे अध्यापनरता अस्ति, अथ च शिक्षा मंत्रालयान्तर्गतं भारतीय ज्ञान परंपरा प्रभागस्य समन्वयिका रूपेणापि कार्यं करोति। नमो नमः महोदये, वार्तावली कार्यक्रमे भवत्याः हार्दिकं स्वागतम् अस्तु। नमो नमः। महोदया, भवती पाण्डिचेरी विश्वविद्यालयात् वैदिक मनोविज्ञान विषये PhD उपाधिं प्राप्तवती। वेदानां मनोविज्ञानेन सह अद्भुतं सम्मिश्रणम् अस्ति। तावत् ज्ञातुम् इच्छामि यत् वेदानाम् अध्ययनं प्रति भवत्याः रुचिः कथम् उत्पन्ना? अस्तु, तर्हि अहं पाण्डिचेरी श्री अरविन्द आश्रमस्य विद्यालये वर्धिता अस्मि। तत्र बाल्यकालात् एव संस्कृतं पाठ्यते। तत्र श्री अरविन्दानां श्रीमातुः च वचनम् अस्ति यत् भारते प्रत्येक बालकेन बालिकया च संस्कृतं ज्ञातव्यम् अस्ति, यतः संस्कृतं भारतस्य आत्मभाषा वर्तते। अतः अतीव लघुवयसः एव तत्र संस्कृतं पाठयन्ति। तत्र अहं वैदिकमनोविज्ञानम् इत्युक्ते श्री अरविन्दानां तत्र वेदानां व्याख्यानं विषये किञ्चित् अध्ययनं कृतं वर्तते। तत्र श्री अरविन्दाः कथयन्ति, अहम् आङ्ग्लभाषायां कथयामि, ते वदन्ति द रिकवरी ऑफ द परफेक्ट ट्रूथ ऑफ द वेदर्स is not merely a desideratum of modern intellectual curiosity but a practical necessity for the future of the human race. इत्युक्ते वेदानां गुह्य रहस्यस्य पुनरपि आविष्कारः तस्य च प्रचारकरणं न केवलम् एक मानसिकी अथवा बौद्धिक प्रकल्पः भवेत्, किन्तु मानवजातेः कृते तत् अनिवार्यं, तत्र तस्य सुखार्थमपि वर्तते इति। ते वदन्ति यत् अहम् इच्छामि तत् ज्ञानं यत् सर्वस्य अपि मूलगूढपर्यन्तं गत्वा अस्मान् सर्वमपि सत्यं ददाति। यस्मिन् विज्ञाते सर्वं विज्ञातमिति वेद इति सः वदति। तदा तेषां शिष्याः सत्यः अस्माकं किञ्चित् दायित्वं भवति यत् वयं तादृशज्ञानस्य पुनरुद्धरणार्थम् अध्ययनम् अन्वेषणं च कुर्मः। एवं कृत्वा ततः संस्कृताध्ययनं, ततः वेदे प्रवेशः। आश्रमे एव भवत्या रुचिः उत्पन्ना संस्कृताध्ययने। सत्यं। महोदय, साधारणतया मनोविज्ञानं समाजशास्त्रादि विषयाः आधुनिकाः प्रतीयन्ते। तर्हि वेदेषु एतेषां विषयाणां कीदृशं वर्णनं प्राप्नोति इति एतत् ज्ञातुम् इच्छामि। अस्तु, निरुक्ते यथा वर्तते, यास्काचार्याः कथयन्ति यत् वैदिकशब्दानां स्तरत्रये अपि विवरणं भवितुम् अर्हति अथवा अर्थबोधः भवितुम् अर्हति। अधिभौतिक, अधिदैविक, अधियाज्ञिक उतः आध्यात्मिकः। तर्हि ते किं वदन्ति यत् यदि वयं शब्दानां प्रत्येकस्मिन् स्तरे अर्थं वयं अन्विषामः अथवा प्राप्नुमः, तदा समानग्रन्थस्यैव अथवा समानमन्त्राणां भिन्नभिन्न अर्थाः उत्पद्यन्ते। यथा यज्ञः इति पदमस्ति, यज्ञः यज् धातोः उतः ततोपि पूर्वं यत् कदाचित् धातुरूपेण ग्रहीतुं शक्यते। यज्ञः इत्युक्ते तस्य अर्थः भवति यत् वयं यद् दद्मः तथा किमपि प्राप्नुमः। तर्हि अस्माकं महर्षयः ते दृष्टवन्तः यत् विश्वे अथवा सृष्ट्यां सर्वदा एक आदानप्रदानः प्रचलति। आदानप्रदानं प्रचलति सर्वेषु स्तरेषु। तर्हि तेषां कथनमस्ति यत् अस्माकं
मानसिकस्तरे अपि वयम् एतादृश आदानप्रदाने प्रयुक्ताः स्मः सर्वदा। तर्हि वयं यदि देवानां पूजनं कुर्मः, देवाः अस्मासु वर्धन्ते। वयं यदि दैत्यानां प्रति अथवा दस्यूनां प्रति अर्चनं कुर्मः, अस्मासु तादृशशक्तयः वर्धन्ते। सामान्यजीवने यदि वयं सद्भावनानां प्रति वयम् अस्माकं पूजाम् अर्पयामः, अस्माकं चिन्तनानि अर्पयामः अथवा दद्मः, तर्हि ते अस्मासु वर्धन्ते, पासिटिव् थिङ्किङ्ग् अस्मासु वर्धते। सामान्यरूपेण संस्कृतस्य पठनपाठनं भाषात्वेन प्रचलति। वयं जानीमः यत् संस्कृतभाषा वैज्ञानिकी भाषा अस्ति। तर्हि अहं ज्ञातुं कामये यत् संस्कृतभाषायाः वैज्ञानिकं वैशिष्ट्यम् अस्मान् दर्शकान् प्रति बोधयतु। एषः अपि महान् प्रश्नः अस्ति। कारणम् एकं तु अस्ति यत् संस्कृतं किमर्थं पठनीयं, तत्र तु नास्ति संशयः। कारणम् अस्माकं भारतीयज्ञानभाण्डारः तस्मिन् वर्तते। अतः संस्कृतं तत्र साध्यम् अथवा माध्यमं भवति तादृशज्ञानस्य प्राप्तये। किन्तु भाषायाः स्वस्य एतादृशं वैज्ञानिकं चरित्रं वर्तते। तस्य अर्थः अस्ति यत् सैकोलिङ्ग्विस्टिक्स् इति भाषाविज्ञानं यद् वर्तते, सत्यं। तत्र एक प्रोफेसर् लेरा बोरोदित्स्की इति काचित् वर्तते। सा वदति यत् वयं यस्याः भाषायाः प्रयोगं कुर्मः, सा भाषा अस्माकं चिन्तनानि प्रभावयति, अस्माकं जीवनदृष्टिं तु प्रभावयति एव। भाषायाः मूलस्तरः अस्ति तस्य ध्वनिः। संस्कृते प्रत्येकस्य ध्वनेः अथवा स्वरस्य उच्चारणे अस्माभिर्बहुविधः तत्र नियमाः करणीयाः भवन्ति। कीदृशः स्पर्शः भविष्यति, कियान् तत्र वायुः प्राणशक्तिर्भविष्यति, सर्वेषां विवेचनम् अस्माभिः करणीयं भवति। मृदु स्वरः अस्ति अथवा कर्कशः भवति, एतादृश प्रत्येकस्य स्वरस्य उच्चारणे एकं विवेचनम् आवश्यकं भवति, निर्णयः आवश्यकः भवति। संस्कृतभाषायां तादृशनिर्णयः न केवलं स्वरोच्चारणे भवति, किन्तु शब्दरचनायाम् अपि भवति। प्रत्येकस्मिन् शब्दे बहु अर्थाः भवितुम् अर्हन्ति। बहु अर्थानां कृते च एकशब्दस्य प्रयोगः भवति। यथा हृदय, हृ इत्युक्ते हरति, द इत्युक्ते ददाति, य इत्युक्ते याति। हृदय तत्र स्वरत्रयेण एव वयं हृदयस्य पूर्णकार्यं विवरयामः तत्र। पुनः व्याकरणदृष्ट्या यदि वयं पश्यामः, अस्माकं प्रत्येकशब्दस्य अन्यशब्देन सह सम्बन्धः कः अस्ति इति बहु सुनिश्चितरूपेण तत्र कथितं वर्तते। व्याकरणे यदा वाक्यकथनं भवति, एकस्य शब्दस्य कीदृशी विभक्तिर्भवति, तस्य ज्ञानार्थम् अस्माभिः अवगन्तव्यमस्ति शब्दान्तः कः अस्ति। अकारः अस्ति, इकारः अस्ति, उकारः अस्ति, कः लिङ्गः अस्ति, लिङ्गस्य च किं वचनम् अस्ति, तत्र का विभक्तिरस्ति। एकस्य शब्दस्य कथनार्थं यदि एतावन्तः निर्णयाः करणीयाः भवन्ति, तद् अस्माकं मनः अतीव तीक्ष्णं करोति, अतीव शीघ्रम् एतद् इफ् दिस् देन् देट्, यदि एतत् तर्हि तत्, अतीव शीघ्रम् अस्माभिर्गणना करणीया। अतः एव भारतीयाः एतत् सङ्गणकशास्त्रे तथा निपुणाः सन्ति। मम वक्तव्यं, मम चिन्तनमस्ति, तस्य कारणं वर्तते यत् अस्माकं रक्ते संस्कृतस्य व्यवस्था वर्तते। भवती IIT खडगपुरे अध्यापनकार्यं करोति। आधुनिकयुगं सञ्चारक्रान्तेः युगम् अस्ति। तत्र अभियान्त्रिकी, प्रौद्योगिकी इत्यादीनां कठिनविषयाणाम् अध्येतारः कुशलाः छात्राः तत्र संस्थाने सन्ति। किं ते प्रविधिविषयैः समं वैदिकं मनोविज्ञानम् अध्येतुं रुचिमन्तः दृश्यन्ते? तर्हि पश्यतु, मनोविज्ञानशास्त्रम् आधारभूतं शास्त्रमस्ति। भारतीयमनोविज्ञानस्य पाठनस्य लाभः अस्ति यत् एते छात्राः प्रथमप्रश्नं पृच्छन्ति, अहं कः, कोऽहम् इति अस्माकं शास्त्राणाम् आह्वानम्। अहं कः, मम काः रुचयः सन्ति, किमर्थम् अहं यत् करोमि तत् करोमि, तद्विषये यथा स्पष्टता वर्धते,
तथा मात्रेण तेषां तस्मिन् क्षेत्रे नैपुण्यं वर्तते। तर्हि एतादृश मनसः स्पष्टतार्थं भारतीयमनोविज्ञानशास्त्रं तत्र वैदिकमनोविज्ञानादिकविषयाणां परिचयेन छात्राणां बहु लाभः भवति। कारणं छात्राः रुचिं प्रदर्शयन्ति, ते मां कथयन्ति यत् अस्मान् एतादृशविषयाः किमर्थं बाल्यकाले पूर्वं न पाठिताः वर्तते। वयं यदि एतादृशविषयान् बाल्यकाले अपठिष्यामः, अद्य वयम् अस्माकं जीवनम् उत्तममार्गेण नेतुं पारयामः स्म। इन्फॉर्मेटिव पावर ऑफ मन्त्रास् विषयमवलम्ब्य भवत्या कार्यं सम्पादितं। सत्यं सत्यम्। एतस्याः प्रभावम् अनुभवन्ति जनाः? अवश्यम् अवश्यम्। तर्हि एकम् उदाहरणम्। अस्तु, अहम् एतत् बहुषु देशेषु अकरवम्। अहं जनान् वदामि, आकारस्य उच्चारणं कुर्वन्तु, उन्मुक्तस्वरेण आकारं कुर्वन्तु। यदा कश्चन एकम् अहम् उदाहरणरूपेण दर्शयामि अत्र, यदि कोऽपि इति स्वरं करोति, तस्य ध्वनेः श्रवणेनैव वयं जानीमः यत् अस्वास्थ्यं वर्तते। अन्यः यदि आ इति स्वरं करोति, तस्य स्वरस्य स्वरगुणस्य श्रवणेनैव जानीमः यत् स्वस्थता वर्तते। आकारस्य माण्डुक्योपनिषदे बहु महत्त्वं वर्तते। श्री अरविन्दमहर्षयः कथयन्ति यत् आकारे पूर्णं विश्वस्य एकं नाम एब्सल्यूट् एक्सिस्टेन्स् इति ते वदन्ति। तत् सम्पूर्ण विश्वं समायाति आकारे। आकारे सम्पूर्णं विश्वं समायाति। तर्हि वयं यदि कमपि वदामः, नेत्रे निमील्य आकारं कुर्वन्तु, ते अनिवार्यरूपेण प्रायः आ इति कथनेन हस्तान् तत्र तथा कुर्वन्ति। महोदये, सर्वान्ते तावत् अस्माकं संस्कृतछात्रेभ्यः उत अस्माकं दर्शकेभ्यः भवत्याः कश्चन सन्देशः? अहम् अस्माकं देशवासिनः एतद् वक्तुम् इच्छामि यत् संस्कृतस्य अध्ययनेन तु प्रप्रथमलाभः अस्ति यत् अस्माकं राष्ट्रस्य बहु वर्षेभ्यः अथवा प्राचीनकालतः यत् यत् ज्ञानं वर्तते तस्य समृद्धेः प्राप्तिः अस्माकं सुलभं भविष्यति यदि वयं संस्कृतं सम्यक् जानीमः। द्वितीयः विषयः अस्ति यत् संस्कृतस्य अध्ययने, पठने, विशेषतया सम्भाषणे अस्माकं संस्कृतीकरणं भवति। अतः एव कृपया संस्कृतं पठतु। जयतु भारतं, जयतु संस्कृतं, जयतु मनुकुलम्। महोदय, वार्तावली कार्यक्रमाय भवत्या समयः कल्पितः। मन्ये अस्माकं दर्शकाः लाभान्विताः भविष्यन्ति। भवत्या अस्माकं वार्तावली कार्यक्रमाय निजसमयः कल्पितः, तदर्थं भूरिशः धन्यवादाः। संस्कृतं विज्ञानं, विज्ञानं संस्कृतम् इति मतिः संवर्धिता प्रज्ञातिथि द्वारा। तर्हि संवर्धयन्तु भवन्तः अपि वार्तावलीम् एतां स्वीयैः स्नेहपूर्णैः सम्प्रेषितवचोभिः। आम्, वार्तावली नित्य नूतन शिखरं स्पृशति इति धिया प्रतीक्ष्यन्ते अस्माभिः दर्शकपत्राणि। न केवलं प्रतिक्रियाः एव प्रेषणीयाः दर्शकाः। आम्, एतत् पाक्षिकः गीतानुवादः अपि प्रतीक्षिताः सन्ति। गीतानुवादाय गीतं तु पुनः स्मारयामः। चंदा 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 कितने चुराए तेरी लीला जादू करी रहना तेरे मेरे नैना जादू करी रहना तेरे मेरे नैना चंदा चंदा एतस्य गीतस्य गेयतानुकूलं मौलिकानुवादः प्रेषणीयः एतस्य मासस्य 29 दिनाङ्कं यावत्। निर्णयः च तदनु अग्रिमे अङ्के ख्यापयिष्यते। प्रियाः दर्शकाः, गमनवेला सम्प्राप्ता। अधुना विरम्यते अस्माभिः। भवद्भ्यः नित्यनूतन वृत्तान्त संवादादिकं ख्यापयितुं पुनः आगमिष्यामः वयम्। तावत् स्वस्थाः सुखिनः च सन्तिष्ठन्ताम्। नमो नमः। शुद्धोऽसि बुद्धोऽसि निरञ्जनोऽसि संसारमाया परिवर्जितोऽसि संसार
स्वप्नं त्यज्य मोहनिद्रां मदालसोल्लापनुवाच पुत्रम् शुद्धोऽसि रेता तनतेऽस्ति नाम कृतं हि कल्पनयाधुनैव पञ्चात्मकं देहमिदं न तेऽस्ति नैवास्य त्वं रोदिषि कस्य हेतु न वा भवान् रोदिति विश्वजन्मा शब्दोऽयमायाद्यमहीशसूनुं विकल्प्यमाना विविधैर्गुणैस्ते गुणाश्च भवता सकलेन्द्रियेषु